Chants of India will help you in understanding the meaning and the significance of selected chants. ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। मृत्युञ्जय महामन्त्र संहिता पाठः। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। घनपाठः। त्र्यम्बकं यजामहे यजामहे त्र्यम्बकं त्र्यम्बकं यजामहे सुगन्धिं सुगन्धिं यजामहे त्र्यम्बकं त्र्यम्बकं यजामहे सुगन्धिं त्र्यम्बकमिति त्र्यम्बकं यजामहे सुगन्धिं सुगन्धिं यजामहे यजामहे सुगन्धिं पुष्टिवर्धनं पुष्टिवर्धनगं सुगन्धिं यजामहे यजामहे सुगन्धिं पुष्टिवर्धनम् सुगन्धिं पुष्टिवर्धनं पुष्टिवर्धनगं सुगन्धिं सुगन्धिं पुष्टिवर्धनम् सुगन्धिमिति सुगन्धिं पुष्टिवर्धनमिति पुष्टिवर्धनम् उर्वारुकमिवेवोर्वारुकमुर्वारुकमिव बन्धनात् बन्धनादिवोर्वारुकमुर्वारुकमिव बन्धनात् इव बन्धनात् बन्धनान् दिवेव बन्धनान् मृत्योर्मृत्योर्बन्धनान् दिवेव बन्धनान् मृत्योः बन्धनान् मृत्योर्मृत्योर्बन्धनान् बन्धनान् मृत्योर्मुक्षीय मुक्षीय मृत्योर्बन्धनात् बन्धनान् मृत्योर्मुक्षीय मृत्योर्मुक्षीय मुक्षीय मृत्योर्मृत्योर्मुक्षीय मामुक्षीय मृत्योर्मृत्योर्मुक्षीय मुक्षीय मामुक्षीय मुक्षीय मा अमृतादमृतान् मामुक्षीय मुक्षीय मा अमृतात् मामृतादमृतान् मामामृतात् अमृतादित्यामृतात्। As with every show, we have a long way to go, and your review and comments will play a big role in helping us get better.